एकत्र किञ्चन महारण्यम् आसीत्। तत्र हरिणः काकः च वसतः। तौ मित्रौ आस्ताम्। एकदा कश्चन जम्बुकः तत्र आगतवान्। अहो, एकः मृगः, एतस्य मांसं केनापि उपायेन भक्षयामि। कः एषः? मित्रा, कुशलं किम्? कुशलमेव। को भवान्? निरालम्बो अहं तव मैत्रीम् इच्छामि। अस्तु, कः एषः? एषः जम्बुकः। अयं सौहृदम् इच्छति। अस्य स्वभावः कीदृशः? स्वभावम् अज्ञात्वा मैत्री न करणीया। मित्र, वनसीमायाम् एकं व्रीहिक्षेत्रम् अस्ति। तत् दर्शयामि। सुभिक्षम् अन्नं खादितुम् इच्छामि। गच्छावः। हरिणः प्रतिदिनं क्षेत्रम् आगत्य व्रीहिम् अखादत्। क्षेत्रपतिना तं ग्रहीतुं तत्र जालं निक्षिप्तम्। हरिणः जाले बद्धः। सः साहाय्यार्थं जम्बुकम् आह्वयत्। रक्ष मां, रक्ष मां। श्वः जालच्छेदं करिष्यामि। मित्र, भवान् मृत इव शयनं करोतु। यदा अहं शब्दं करोमि तदा धावतु। आम्। एषः हरिणः मृतः खलु? जालं कर्तयामि। का का का। आपदि मित्रं जानीयात्।